राम राम। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। शारदा शारदाम्भोजवदना वदनाम्बुजे, सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत्, तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। असाध्य साधक स्वामिन्, असाध्यं तव किं वद? रामदूत दया सिन्धो, मत्कार्यं साधय प्रभो। राम राम राम। स्वागतम्, welcome to all of you for today's class of Learn to Chant Vishnu Sahasranama Stotram. In the last class, we started chanting the full line. In the previous classes, we were chanting pada by pada. Then in the last class, we started chanting one full line. विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः, like that we started chanting. I guess we completed till 90th shloka. We will continue from there today. That is what we will do. And then we will go back once again. We will try to chant once again from 1 to 108, as many shlokas as we can cover, so that it becomes one more practice for you. So we will chant it once again so that you can hear and practice along with us. So that the chanting is what will happen today. Before we start the chant, I also wanted to announce, or rather ask for feedback. This I was supposed to do last week in the last class, but I forgot. Before that also we were supposed to do, but I forgot about it. क्षम्यताम्. So our team has put lot of efforts in putting these slides that you see here on the screen. While it looks beautiful for us, there is good amount of work that is gone in terms of putting this slides for us, putting these text for us. With it has the shloka with all the correct grammatical peculiarity with the split, etc. It is correctly there. Now then it is also there, the transliteration is also there. Then we have also added the meanings for each of the nama. Many of you have already seen this. Some of you would have already following it. Maybe some of you would have noticed, maybe or not noticed also. So there is good amount of effort that has gone in terms of doing research on what is the meaning. When I say meaning, different text has different meanings. So kind of looking into all those texts and coming to an understanding of what is a universally understood meaning and then putting it, there is huge. And then the other thing is also in terms of putting everything in a neat format, right? That is also, there's a good amount of effort that has gone. So what we want is we want to hear some feedback from you in terms of how in this journey of learning to chant Vishnu Sahasranama Stotram, how is this text has helped you? Whether these Devanagari Lipi has helped you, or the transliteration in English has it helped, has the meanings has added value to you? Because what happens is there was some people who are also saying, okay, when I say Vishwam, I see the meaning here, one who manifests as the universe. So every time when I say Vishwam, this Meaning comes to me. So I can understand more, I can understand the meaning, so I can enjoy more when I am chanting the Vishnu Sahasranama Stotram. So that is also, some people also give the feedback. So we want to hear your feedback in terms of how has that helped you in terms of in this journey. Now, it can also be okay, let's say if you have not seen this at all, no sir, I was focusing only on this blue, which is Devanagari, or which is red, which is the transliteration. Only these two I was focusing, I was not looking at, which is fair. We can please give us that feedback also. We'll try to see how we can kind of improve on. So we definitely want to hear this feedback. You should be getting a email, either a Google form or something. You should be getting, either you would have already got it or you will receive it, let's say tomorrow or so. Please take some time. When I say take some time, it will not take much time, maybe less than 5 minutes. Please take some time to give us some feedback in terms of how has this helped you, what has helped, what has not helped. Give us some feedback that will help us to kind of improvise on for the next batches to come. Or if there's something that we can correct immediately, we'll do that. Or for the next batches, it will be a good input for us. So please take some time to give us feedback, and then give us the feedback as soon as possible. That will be very helpful. Maybe once you get an email tomorrow or so, please try to respond back immediately so that we can act on those feedback. That will be helpful. Dhanyavadaha. With that, we will continue to the chanting. I guess last time we chanted till 90, but maybe what we'll do is we will, some people left also maybe slightly early because it was late. So we'll start from 81 again, 81 to 108, and we will start from 1 again. So keep following like you will, like all of us did in the last class. Once I will chant, second time Shivani will chant. When Shivani is chanting, you be on mute and chant along with us. So that will be like a practice for us. So like it will be like all of us chanting together. So all of you will be on mute and kind of chanting. So it will be like a mass chanting, all of us in our own place we are chanting. So that's how it will be, and it will be practice for all of us. Please do chant when we after the first time when I chant. Okay. Shivani, shakyate va? Aam mahodaya. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषम् पराशरात्मजं वन्दे शुकतातन्तपोनिधिं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। As you would have noticed, there is slight change in the raga that I'm chanting today. This is the normal raga, which is kind of chanted mostly widely. So we'll try to kind of do in the same raga, so that's how we will try to practice. So it becomes easier when you are practicing on a day-to-day basis. Tejo vrushodyutidharah sarvashastra varah pragraho nigraho vyagro naikashringo gadagrajah. तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थश्चाणूरान्ध्रनिषूदनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुबृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः। अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः। भारभृत्कथितोर्योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः। भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमश्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षी लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। सनात् सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्माधिर्भीमो भीमपराक्रमः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जन जन्मादिर्भीमो भीम पराक्रम। आधारनिलयो धाता पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। आधारनिलयो धाता पुष्पः सः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरातिगः। भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च। यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति। शङ्खभिन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। Once again, Vanamali. Vanamali गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु ॐ नम इति। श्रीवासुदेवोऽभिरक्षतु ॐ नम इति। Okay, we will start from 1 again and see how much we can cover so that it will be like a practice. We can hear, I guess there was one request, there were some shlokas which people wanted to hear once again. So we'll try to cover as many as possible. Om Vishwasmai Namaha. Om Vishwasmai Namaha. Vishwam Vishnurvashatkaro Bhuta Bhavya Bhavat Prabhuh Bhutakrit Bhuta Bhridbhavo Bhutatma Bhuta Bhavanah. विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः। भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदान्नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। योगो योगविदान्नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। सर्वः शर्वः शिवस्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः। अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। वसुर्वसुमनाः सत्यः समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः। लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादितः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमानमेयात्मा महादिधृक्। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्य वपुः श्रीमानमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवर्तको वह्निरनिलो धरणीधरः। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्कुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः। वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह। महीधरो महाभागो वेगवानमिताशनः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह। महीधरो महाभागो वेगवानमिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्री वासुदेवोऽभिरक्षतु ओं नम इति। श्रीवासुदेवोऽभिरक्षतु ॐ नम इति। We will stop here. We could do only till 50th shloka. Maybe there are many people who might have some questions in terms of how are we doing, any questions. So if you have any questions, please, you can raise hands and maybe I'll call out the names and then we can see how many questions that we can answer. When I call out the name, you can unmute and ask the question. Okay, somebody has asked, has the session started? Of course, yes. Hopefully you were able to log in later. Can we please get this script uploaded in the course? Sure. I guess if this, I will follow up with the team to ensure that this script is up. We'll do that. We don't have the script loaded. Okay, same thing. So if we, I will have, I'll try to have the script uploaded on the homepage so that you will be able to see this. With that, if you have any questions, please feel free to raise hands. You can raise hands and then I can call out the names. Asha Bhagini, if you have a question, you can unmute and ask the question. Ram Ram Ram, sir. Can you Ram, hear Ram, Ram. Yes, I can hear. Ram Ram Ram. Please go ahead. Sir, I have a doubt in the pronunciation. Nowadays, we are saying, instead of just an example, in the 49th shloka, Yes. Suvrata Sumukha Sushma Sughosha Sughra Sughrat Manoharo Jita Krodho, instead of Krodhaha. So where do we have to say Krodhaha and where do we have to say Krodho? It's coming in many shlokas like this. So Correct. I'm a little confused where we have to say that O ki matra and where we are supposed to say Visarga. Okay. So I guess we touched upon this. If we split the shloka pada by pada, let's say, which you said 49th, right? Let's take this. Yes, 49. Suvrata Sumukha Sukshmaha Sughosha Sukhada Suhrite Manoharo Jita Krodhaha Veerabahurvidaranaha. That is how we learnt when we are learning, right? Correct. Now we are saying Manoharo Jita Krodho Veerabahurvidaranaha. Now you would also have noticed that when we were learning the shloka, we were saying Manoharo Jita Krodhaha Veerabahurvidaranaha. Now I am chanting Manoharo Jita Krodho Veerabahurvidaranaha. I am chanting the full line together, which means the full line, when I am chanting, it becomes a Samastapada, and that is where I am chanting, the Okara comes there. If I am splitting pada by pada, it is actually Manoharaha Jita Krodhaha Veerabahuhu Vidaranaha, each word split by split, right? Or Manoharo Jita Krodhaha Veerabahur Vidaranaha. So where do we have to kind of, so if there is, if we split at the pada by pada, Visarga comes. Otherwise, if it is a Visarga, in most of the places it will be a Okara. That is how we written in this script. That is where it comes. Hope it answers your question. Yes, sir. So is this script loaded, sir? Not yet. That's what some people asked. Is this script is not loaded? This is the script which is widely available, but I will ensure that this script gets uploaded on the course page. I guess it is not. So I will try to, I will ensure this gets uploaded there too. Thank you so much, sir. Dhanyavadaha. Dhanyavadaha. You can go on mute. I'm not sure it is Rama or Rama. You can It's unmute. Rama. Rama Bhagini, please. So today you covered up to the full 1,000, 1,107 or 108, right? So after that also you read something. What is that part of? Yes. So there is, so now in the first class, I guess we spoke about, so in the Vishnu Sahasranama Stotram, there are three parts. One is Purva Bhitika, then the actual Vishnu Sahasranama Stotram, Sahasranama, and then the Phalashruti. So what we have learned till now is, we have learned the Purva Pithika, which is from Shuklambaradharam Vishnum till Chayayam Parijatasya, that is Purva Pithika. Then we started learning Vishwam Vishnu Shatkaro, that is where the Sahasranama starts, and then till Vanamali Gadishaki, that's where we learned. We are yet to learn Phalashruti, which is Shri Bhishma Uvacha Iti Idam Kirtaniyasya. We are yet to learn. We have not learnt yet. So that is still there. So we have not completely learnt yet. So that is Phalashruti. We will start learning maybe after 1 or 2 class. The reason why the chanting now is so that it becomes practice for all of us. Moving forward, we will practice this, and then maybe after 1 or 2 class, we will start learning the Phalashruti also. Okay, so then I had printed this from the online that's available. So that is what it seems like you have. So I don't need to download what you have. You will be providing, right? So the reason, yes and no, because Vishnu Sahasranama is the widely used one, the same script, but there could be some changes in the grammatical peculiarity. There will be, I don't say in all the changes it is there, but it is advised if you can go through the same script, because there are some pronunciation tips or errors in some of the publications or some of the online versions. So it will be good if you can download this and keep it, which is there on the homepage. So this will also get uploaded. After that, it will be good if you can kind of follow this. That will be. But if you follow the other versions, there will be not much of a difference. As long as you are chanting it with the right pronunciation, it should be good. Definitely. Yes. Okay. Namaskar. Namaskar. Kirti, do you have a question? Please unmute and ask the question. Namaskaram. I have a question. I want to add this question to the previous participant who has asked about the 49th shloka. So in the first line, there is a visarga. So there is no O matra there, right? Only in the second line there is O matra. So I wanted to know like where O matra comes and where we have to chant visarga. Okay. If we have to go little much more, it goes to little different aspects of the Vyakarana. So I don't want to get in there. The easiest one for this, with respect to 49th shloka, we have, while we are learning the shloka, what we saw was that when visarga is followed by sakara, additional sakara comes, right? So what we do is, Surata sumukha sukshma sughosha sukhada surate. So in all the places, visarga is followed by sakara, and hence additional sakara comes. Here it is not there, we are making. Now, that is not applicable in all the places. This is with respect to this shloka, right? Okay. So we can, so for each of the shloka where there is okara is not there, there is different rule. I don't want, again, this is not, we are not getting into the Vyakarana, but follow the script for now. Maybe in some other class, when I say some other class, some other, not in this course, maybe in some other course, we can talk about where this comes, where it doesn't come. We can talk about it. But for now, yeah, wherever okara is, we will kind of chant it. But in this first line, because it is visarga followed by sakara, it will be additional sakara comes and then we chant there. Okay, I have another question. Sure. The script is slightly different from the previous one that we were using. So is there any change for the Purva Pitika as well? Or is it only for Vishnu Sahasranamam? No, so the, okay, if you are referring to the one which you are seeing on the screen now. Yeah, this one. Right? Yeah, so this is the only thing is the difference is that it was split at the pada. Like one quarter of the shloka was split. Now in this script, it is full line. That is the only difference. Similarly, yes, if you go to the Purva Pitika also, maybe there are few places where it will be. So when this gets uploaded on the homepage, you will be able to see it. Okay, thank you so much. Thank you. Dhanyavadaha. I don't think there are any other questions. We are also on time. Dhanyavadaha. Thank you. I know this for fun, for some days this will be slightly confusing, but as we start practicing more and more, we will be able to chant. All of us will be able to chant in the same way. We will practice more. That is what I would suggest. I will take this one action in terms of uploading this. I repeat once again, as I said in the beginning of the class, there will be a survey that will be sent to you. Please answer the survey. This is more on in terms of is the meaning useful, is the split useful, is this highlight useful, etc. Those kind of things. On the text part of it, any feedback that you have, please share your feedback after answering the survey. That will be very helpful for us to kind of improve, and also for this batch and also for the next batch. Sarve bhavantu sukhinah, sarve santu niramayaah, sarve bhadrani pashyantu, ma kaschid dukkha bhag bhavet. Om Shanti Shanti Shanti. Ram Ram Ram. See you all in the next class. Ram Ram Ram.